ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः। अथ श्री पंचामृत अभिषेक विधि प्रारभ्यते। हाथ में पुष्पांजलि लेवे। श्रीमज्जिनेन्द्रमभिवन्द्य जगत्त्रयेशं स्याद्वादनायकमनन्तचतुष्टयार्हं श्रीमूलसङ्घसुदृशां सुकृतैकहेतु जैनेन्द्रयज्ञविधिरेश मयाभ्यधायि। पुष्पांजलि करें। ओम ह्रीं क्षीं भूस्वाहा स्नपन प्रस्तावनाय पुष्पांजलिं क्षिपेत्। यज्ञोपवीत अलंकार आदि को स्पर्श करें अथवा उसको धारण करें। श्रीमन्मन्दर सुन्दरे शुचिजलैर्धौतैर्सदरे भाष्यति पीठे मुक्तिवरं निधाय रचितं त्वत्पादपुष्पस्रजा इन्द्रोऽहं निजभूषणार्थममलं यज्ञोपवीतं दधे मुद्राकङ्कणशेखरानपि तथा जैनाभिषेकोत्सवे। ॐ नमो परमशान्ताय शान्तिकराय पवित्रीकृतायाहं रत्नत्रयस्वरूपं यज्ञोपवीतं दधामि। मम गात्रं पवित्रं भवतु अर्हं नमः स्वाहा। अपनी हथेली में, बाएं हाथ की हथेली में चंदन लेकर के 9 अंगों पर तिलक लगाएं। सौगंध्य संगत मधुव्रत झंकृतेन संवर्ण्यमानमिव गन्धमनिन्द्यमादौ आरोपयामि विबुधेश्वर वृन्दवन्द्यं पादारविन्दमभिवन्द्य जिनोत्तमानाम्। ॐ ह्रीं परमपवित्राय नमः। आगमोक्त नवांगेषु चन्दनानुलेपनं करोमि स्वाहा। ॐ ह्रीं परमपवित्राय नमः। आगमोक्त नवांगेषु मस्तके ललाटे कर्णयोः कण्ठे हृदये नाभौ भुजाभ्यां पहुचाभ्यां कण्ठे चंदनानुलेपनं करोमि स्वाहा। इसके पश्चात भूमि शुद्धि करें, अर्थात जिस चौकी पर भगवान का जलवट अर्थात अभिषेक पात्र आप विराजमान करने वाले हैं, उस चौकी की अर्थात चौरंग की जल के द्वारा शुद्धि करें। ये सन्ति केचिदिह दिव्यकुलप्रसूता नागाः प्रभूतबलदर्पयुता भुवोधः संरक्षणार्थममृतेन शुभेन तेषां प्रक्षालयामि पुरतः स्नपनस्य भूमिम्। ॐ ह्रीं पवित्रजलेन भूमिशुद्धिं करोमि स्वाहा। तत्पश्चात जो जलवट है यानी जिनेंद्र प्रतिमा को विराजमान करने का पात्र है, उसकी जल के द्वारा शुद्धि करें। क्षीरार्णवस्य पयसां शुचिभिः प्रवाहैः प्रक्षालितं सुरवरैर्यदनेकवारम् अत्युद्गमद्य तदहं जिनपादपीठं प्रक्षालयामि भवसंभवतापहारी। ॐ ह्रां ह्रीं ह्रूं रौं रः नमोर्हते भगवते श्रीमते पवित्रतरजलेन पीठप्रक्षालनं करोमि स्वाहा। तत्पश्चात चंदन केसर आदि के द्वारा उस जलवट पीठ पर श्रीकार लेखन करें। श्री शारदा सुमुख निर्गत बीजवर्णं श्रीमंगलीकवर सर्वजनस्य नित्यं श्रीमत्स्वयं क्षयति तस्य विनाशविघ्नं श्रीकारवर्णलिखितं जिनभद्रपीठे। ॐ ह्रीं श्रीं अर्हं श्रीकारलेखनं करोमि स्वाहा। इसके उपरांत दीपक प्रज्वलित करें। अज्ञानध्वान्तिनाशार्थं ज्ञानज्योतिः प्रकाशकं पापप्रणाशकं दीपमन्तः प्रज्वालयाम्यहं, मन्तः प्रज्वालयाम्यहम्। ॐ ह्रीं अज्ञानतिमिरहरणार्थं मङ्गलदीपं प्रज्वालयामि स्वाहा। अब 10 दिक्पालों के 10 दिशाओं में अर्घ चढ़ाएं। 10 दिशा अर्थात पूर्व, आग्नेय, दक्षिण आदि। इन्द्राग्निदण्डधर नैऋतपाशपाणि वायुत्तरेण शशिमौलिफणीन्द्रचन्द्रः आगत्य यूयमिह सानुचराः सचिह्ना स्वं स्वं प्रतीक्षत बलिं जिनपाभिषेके। दशों दिशाओं में अर्घ्य चढ़ाएं। सर्वप्रथम पूर्व दिशा में ॐ आं क्रों ह्रीं इंद्र आगच्छ आगच्छ इंद्राय स्वाहा। आग्नेय दिशा ॐ आं क्रों ह्रीं अग्ने आगच्छ आगच्छ अग्नये स्वाहा। दक्षिण दिशा में ॐ आं क्रों ह्रीं यम आगच्छ आगच्छ यमाय स्वाहा। नैऋत्य दिशा ॐ आं क्रों ह्रीं नैऋत आगच्छ आगच्छ नैऋताय स्वाहा। पश्चिम दिशा ॐ आं क्रों ह्रीं वरुण आगच्छ आगच्छ वरुणाय स्वाहा। वायव्य दिशा ॐ आं क्रों ह्रीं पवन आगच्छ आगच्छ पवनाय स्वाहा। उत्तर दिशा ॐ आं क्रों ह्रीं कुबेर आगच्छ आगच्छ कुबेराय स्वाहा। ऐशान्य दिशा ॐ आं क्रों ह्रीं ऐशान आगच्छ आगच्छ ऐशानाय स्वाहा। अब धरणेंद्र का अर्घ आग्नेय दिशा में चढ़ाएं। ॐ आं क्रों ह्रीं धरणीन्द्र आगच्छ आगच्छ धरणीन्द्राय स्वाहा। अब सोम का अर्घ नैऋत्य दिशा में चढ़ाएं। ॐ आं क्रों ह्रीं सोम आगच्छ आगच्छ सोमाय स्वाहा। सभी का समुच्चय अर्घ चढ़ाएं। ॐ ह्रीं इंद्रादि दश दिक्पालकेभ्यो इदम् अर्घ्यं पाद्यं गन्धं दीपं धूपं चरुं बलिं स्वस्तिकम् अक्षतं यज्ञभागं च यजामहे यजामहे प्रतिगृह्यतां प्रतिगृह्यतां स्वाहा। एक अर्घ और देवी। ॐ आं क्रों ह्रीं चतुर्विंशति तीर्थंकर संबंधी समस्त यक्ष यक्षी षण्णवति क्षेत्रपालाः तुभ्यमिदमर्घ्यं पाद्यं गन्धं दीपं घृतं चरुं बलिं स्वस्तिकम् अक्षतं यज्ञभागं च यजामहे यजामहे प्रतिगृह्यतां प्रतिगृह्यतां स्वाहा। शासन देवी पद्मावती का अर्घ। ॐ ह्रीं श्रीं क्लीं ऐं अरं पार्श्वनाथ भक्त धरणेन्द्र भार्या श्री पद्मावती महादेवी तुभ्यमिदमर्घ्यं पाद्यं गन्धं दीपं घृतं चरुं बलिं स्वस्तिकम् अक्षतं यज्ञभागं च यजामहे यजामहे प्रतिगृह्यतां प्रतिगृह्यतां स्वाहा। क्षेत्रपाल देव का अर्घ। भूक्षेत्रपाल जिन प्रतिमांक भाल दंष्ट्राकराल जिन शासन रक्षपाल तैलाहि जन्म गुड़ चंदन पुष्प धूपैर भोगं प्रतीच्छ जगदीश्वर यज्ञ काले विमल सलिल धारा मोदगंधाक्षतौगैः प्रसवकुल निवेद्यैर् दीपधूपैः फलौगैः पटः पटुतरोगैः वस्त्रसद्भूषणोगैः जिनपतिपदभक्त्या ब्रह्मणं प्रार्चयामि। ॐ आं क्रों ह्रीं अत्रस्थ विजयभद्र वीरभद्र माणिभद्र भैरवापराजित पंचक्षेत्रपालाः अत्र जिनालय संबंधी भूमि संबंधी नगर संबंधी संघ संबंधी क्षेत्रपालाः तुभ्यम् इदम् अर्घ्यं पाद्यं गन्धं दीपं घृतं चरुं बलिं स्वस्तिकम् अक्षतं यज्ञभागं च यजामहे यजामहे प्रतिगृह्यतां प्रतिगृह्यतां स्वाहा। इसके उपरांत अभिषेक पीठ के चारों कोनों में 4 कलश विराजमान करें और उसमें जल भर दें और उसके उपरांत जब ये श्लोक और मंत्र बोला जाता है तब उनमें पुनः जल की धारा, दूध की धारा उसमें क्षेपण करते जाएं और उसमें लवंग, पुष्प, फल आदि से भी उसे पूर्ण कर सकते हैं। तो इस प्रकार से यह श्लोक मंत्र बोला जा रहा है। चारों कलशों में जल और दूध की धारा। छोड़ते जाएं। मध्य में पंचम कलश की भी स्थापना कर सकते हैं। अगर अभिषेक पीठ के चारों कोनों में अगर जगह ना हो तो उसके सामने भी आप 4 कलश की स्थापना कर सकते हैं और बीच में मध्य कलश अर्थात पूर्ण कलश की स्थापना भी कर सकते हैं। उन चारों कलशों पर स्वस्तिक आदि बनाना चाहिए। सत्पल्लवार्चित मुखान् कलधौत रूप्य ताम्रारकूटघटितान् पयसा सुपूर्णान् संवायतामिव गतांश्चतुरः समुद्रान् संस्थापयामि कलशाजिनवेदिकान्ते। अब इस मंत्र के साथ में चारों कलशों में जल और दूध की धारा छोड़ते जाएं। ओम राम ह्रीं ह्रूं रौं ह्रः नमो रते भगवते श्रीमते पद्म महापद्म तिगिंच केशरी पुंडरीक महापुंडरीक गंगा सिंधु रोहित रोहितास्या हरिधरी कांता सीता सीतोदा नारी नरकांता सुवर्णरूप्यकुला रक्ता रक्तोदा क्षीराम्भोः निधि शुद्धजलं सुवर्णघटं प्रक्षिप्तं नवरत्नगन्धपुष्पाक्षताभ्यर्चितमामोदकं पवित्रं कुरु कुरु झं झं ध्रुं ध्रुं वं वं मं मं हं हं सं सं तं तं पं पं द्रां द्रां द्रीं द्रीं अस्याउसा नमः स्वाहा। इसके उपरांत श्री जिनेंद्र प्रतिमा को जिनालय अथवा चैत्यालय से पांडुक शिला पर विराजमान करने हेतु अर्घ्य चढ़ाएं जिनालय अथवा चैत्यालय में जाकर। नाथ त्रिलोक महिताय दश प्रकार धर्माम्बुवृष्टि परिषिक्त जगत्रयाय अर्घं महार्घ गुणरत्न महार्णवाय तुभ्यं ददामि कुसुमैर्विशदाक्षतैश्च। ॐ ह्रीं त्रिलोकमहिताय जिनेन्द्राय जलादि अर्घ्यं निर्वपामिति स्वाहा। इसके उपरांत जिनेंद्र प्रतिमा के समक्ष पुष्पांजलि क्षेपण करें पुष्प लेकर। जन्मोत्सवादि समयेषु यदीय कीर्तिं सेन्द्राः सुराः प्रमदभारनताः स्तुवन्ति तस्याग्रतो जिनपतेः परया विशुद्ध्या पुष्पांजलिं मलयजार्द्रमुपाक्षिपेऽहम् इति पुष्पांजलिं क्षिपेत्। हाँ, अब श्री जिनेंद्र प्रभु की प्रतिमा को मस्तक ढाक कर विनय पूर्वक मस्तक पर विराजमान करके पांडुकशिला की तरफ प्रस्थान करें और पांडुकशिला पर जाते हुए घंटी आदि वाद्य बजाएं और उस पांडुकशिला की अर्थात जहाँ पर अभिषेक पीठ आपने तैयारी की है वह अभिषेक पीठ की 3 प्रदक्षिणा करें और यह श्लोक उच्चारण करते जाएं। यं पाण्डुकामलशिलागतमादिदेव मस्नापयन् सुरवराः सुरशैलमूर्ध्नि कल्याणमीप्सुरहमक्षततोयपुष्पैः सम्भावयामि पुरैव तदीयबिम्बम्। ॐ ह्रीं श्रीं क्लीं ऐं अरं श्री धर्मतीर्थाधिनाथ भगवन् इह पाण्डुकशिलापीठे तिष्ठ तिष्ठ स्वाहा जगतः सर्वशान्तिं करोतु। अष्टद्रव्य लेकर के श्री जिनेंद्र देव के चरणों में पुनः अर्घ्य चढ़ाएं। उदक चंदन तंडुल पुष्पकैः चरुसुदीप सुधूप फलार्घ्यकैः धवल मंगल गान रवाकुले जिन गृहे जिननाथमहं यजे। ॐ ह्रीं श्री परमदेवाय वृषभादि वीरांत चतुर्विंशति तीर्थंकरेभ्यो जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिवि पुष्पांजलिं क्षिपेत्। यहाँ कोई गुरुदेव गुरुवृंद विराजमान है तो उनके चरणों में भी अर्घ्य लेकर अभिषेक हेतु निवेदन करें, अर्घ्य चढ़ाएं। गुरु चरणों में अर्घ्य समर्पित करें। उदक चंदन तंडुल पुष्पकैः चरुसुदीप सुधूप फलार्घ्यकैः धवल मंगल गान रवाकुली जिन गृहे गुरुराज महम्यजी। ओम रुम परम पूज्य गुरुदेव चरणेभ्यो जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिवि पुष्पांजलिं क्षिपे। अथ श्री गुरुवावली। गुरुवावली पढ़ते समय हाथ जोड़ें और गुरुवावली के अंतिम में पुष्पांजलि क्षेपण करना चाहिए। श्रेयः पद्मविकासवासरमणिः स्याद्वादरक्षामणिः संसारोरगदर्पगारुणमणिः भव्योघचिन्तामणिः आश्रान्ताक्षय शान्तिमुक्तिमहिषी सीमन्तमुक्तामणिः श्रीमद्देवशिरोमणिः विजयते श्रीशान्तिनाथो जिनः श्रीपार्श्वनाथो जिनः। आहाराभयभैषज्य शास्त्रदानदत्तावधानानां खण्डस्फुटित जीर्ण नूतन श्रीजिन चैत्य चैत्यालय धारणैकधीराणां यात्रा प्रासाद प्रतिष्ठादि सप्तक्षेत्र धन वितरणैकशीलानां तर्क व्याकरण छन्दालंकार साहित्य काव्य नाटकाभिधान निमित्त शास्त्र सिद्धांत महापुराणादि शास्त्र सरोज रसास्वादन मदोत्कट मधुकरायमानानां निजकुल कमल विकासनैकमार्तण्डानाम् आश्रित श्री जिनकल्पवृक्षः श्रीजिनगन्धोदकेन पवित्रकृतोत्तमांग शुद्ध सम्यक्त्वादि द्वादशरत्नाकरः संघभारधुरन्धरः राजसभा शृङ्गारसारः सदा गुरुवाज्ञा प्रतिपालक इत्यादि अनेक गुणगणालंकृतानां श्रीमत् श्री अमुकनगरे चतुर्विंशति तीर्थंकर पदकमल आराधकानां परम पूज्य गुरुदेव संघस्य समस्त चतुर्विध संघानां पुण्यार्थं मंगलार्थं तुष्टिपुष्ट्यर्थं आरोग्य ऐश्वर्य समृद्ध्यर्थं भव्यजनैः क्रियमाणे श्रीजिनेश्वराभिषेके सावधानाः भवन्तु सर्वे जनाः। घंटा आदि वाद्य बजाएं और श्री जिनेंद्र भगवान का अभिषेक प्रारंभ। सर्वप्रथम जलाभिषेक। दुरावनम्र सुरनाथ किरीट कोटि संलग्न रत्न किरण छविधूसराङ्घ्रिं प्रस्वेद तापमलमुक्तमपि प्रकृष्टैर्भक्त्या जलैर्जिनपतिं बहुधाभिषिञ्चि। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो अर्हति भगवते श्रीमते जलाभिषेकं करोमि स्वाहा करोमि स्वाहा करोमि स्वाहा। चौबीसों प्रभु की पूजन को मैं भक्ति भाव से आता हूँ। अब जल की धारा करके मैं जिनवर को अर्घ चढ़ाता हूँ। ॐ ह्रीं जलेन अभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपे। इसके उपरांत श्री जिनेंद्र देव का इक्षु रसाभिषेक करेंगे। भक्त्या ललाट तट देश निवेशितोच्चे हस्ते स्तुता सुरवरासुरमर्त्यनाथे तत्काल पीलित महेक्षुरसस्य धारा सद्य पुनातु जिनबिम्बगतैव युष्मान्। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो अर्हते भगवते श्रीमते इक्षुरसाभिषेकं करोमि स्वाहा करोमि स्वाहा करोमि स्वाहा। चौबीसों प्रभु की पूजन को मैं भक्ति भाव से आता हूँ। अब इक्षु रस की धारा कर जिनवर को अर्घ्य चढ़ाता हूँ। ओम ह्रीं इक्षुरसेन अभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपे। अन्य फलों से उनके रस का अभिषेक। सुस्निग्धेर नवनालिकेर फल जय रामरादिजातैस्तथा पुण्ड्रेक्ष्वादि समुद्भवैश्च गुरुभिः पापापहैरञ्जसा पीयूषद्रवसन्निभैर्वररसैः सज्ज्ञानसम्प्राप्तये सुस्वादैरमलैरलं जिनविभुं भक्त्यानगं स्नापये। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो रति भगवते श्रीमते रसाभिषेकं करोमि स्वाहा, करोमि स्वाहा, करोमि स्वाहा। चौबीसों प्रभु की पूजन को मैं भक्ति भाव से आता हूँ। अब रस की धारा देकर मैं जिनवर को अर्घ्य चढ़ाता हूँ। ॐ ह्रीं सर्व रसैरभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपे। घी की धारा घृताभिषेक। उत्कृष्ट वर्ण नव हेम रसाभिराम देह प्रभावलय संगम लुप्त दीप्तिं धारां घृतस्य शुभगन्ध गुणानुमेयां वन्देर्हतः सरभसं स्नपनोपयुक्ताम्। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो रते भगवते श्रीमते घृताभिषेकं करोमि स्वाहा, करोमि स्वाहा, करोमि स्वाहा। चौबीसों प्रभु की पूजन को मैं भक्ति भाव से आता हूँ। अब घृत की धारा देकर मैं जिनवर को अर्घ्य चढ़ाता हूँ। ॐ ह्रीं घृतेन अभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपेत्। दुग्धाभिषेक। कलशों में दूध भर के जिनेंद्र देव की परम आह्लाद के साथ में अभिषेक वंदना करें। जिनवर का अभिषेक महोत्सव मंगलमय सुखकारी, मंगलमय सुखकारी। पंचामृत के कलश ढुराए मिलकर सब नर नारी। जिनवर का अभिषेक महोत्सव मंगलमय सुखकारी, मंगलमय सुखकारी। संपूर्ण शारद शशांक मरीचि जाल संदेरिवात्मयशसामिव सुप्रवाहै। क्षीरैर्जिनाः शुचितरैरभिषिच्यमानाः सम्पादयन्तु मम चित्तसमीहितानि। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो अर्हते भगवते श्रीमते दुग्धाभिषेकं करोमि स्वाहा, करोमि स्वाहा, करोमि स्वाहा। चौबीसों प्रभु की पूजन को मैं भक्ति भाव से आता हूँ। अब दूध की धारा करके मैं जिनवर को अर्घ्य चढ़ाता हूँ। ॐ ह्रीं दुग्धेन अभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपेत्। दधि द्वारा जिनेंद्र भगवान का अभिषेक। दुग्धाब्धिवीचि पय संचित फेन राशि पांडुत्व कान्तिमवधीरयतामतीव दध्नांगता जिनपतेः प्रतिमां सुधारा संपद्यतां सपदि वाञ्छित सिद्धयेनः। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं क्ष्वीं क्षीं द्रां द्रां द्रीं ध्रीं द्रावे द्रावे। ॐ नमो अर्हते भगवते श्रीमते दध्नाभिषेकं करोमि स्वाहा, करोमि स्वाहा, करोमि स्वाहा। चौबीसों प्रभु के पूजन को मैं भक्ति भाव से आता हूँ। अब दधि की धारा देकर मैं जिनवर को अर्घ्य चढ़ाता हूँ। ॐ ह्रीं दधिना अभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपेत्। सर्वोषधि से भगवान का अभिषेक। संस्नापितस्य घृतदुग्धदधिक्षुवाहै सर्वाभिरौषधिभिरर्हत उज्ज्वलाभिः उद्वर्तितस्य विदधाम्यभिषेकमेला कालीय कुङ्कुमरसोत्कटवारिपूरैः। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं क्ष्वीं क्षीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो अर्हते भगवते श्रीमते सर्वौषधि अभिषेकं करोमि स्वाहा, करोमि स्वाहा, करोमि स्वाहा। चौबीसों प्रभु की पूजन को मैं भक्ति भाव से आता हूँ। सर्वौषधि धारा करके मैं जिनवर को अर्घ चढ़ाता हूँ। ॐ ह्रीं सर्वौषधिनाभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपेत्। चारों विदिशाओं में जो चार कलश हैं उनके द्वारा श्री जिनेंद्र देव का अभिषेक। इष्टेर्मनोरथ शतैरिव भव्य पुंसां पूर्णैः सुवर्णकलशैर्निखिलावसानं संसार सागर विलंघन हेतु सेतु माप्लावये त्रिभुवनैकपतिं जिनेन्द्रम्। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं ह्रीं ह्रीं क्ष्वीं क्षीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो अर्हते भगवते श्रीमते चतुकलशाभिषेकं करोमि स्वाहा, करोमि स्वाहा, करोमि स्वाहा। चौबीसों प्रभु की पूजन को मैं भक्ति भाव से आता हूँ। चतुकलशों की धारा करके मैं जिनवर को अर्घ चढ़ाता हूँ। ॐ ह्रीं चतुःकलशैः अभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपेत्। श्री जिनेंद्र प्रतिमा पर चंदन का लेपन करें। संशुद्ध शुद्ध्या पर्या विशुद्ध्या कर्पूर सम्मिश्रित चंदनेन जिनेन्द्र देहो परिकुङ्कुमेन जिनस्य देवा सुरपूजितस्य विलेपनं चारु करोमि भक्त्या, विलेपनं चारु करोमि भक्त्या। इति चंदनानुलेपनं करोमि स्वाहा। नाना सुगंधित पुष्पों के द्वारा मंगल वाद्यों के साथ में श्री जिन प्रतिमा पर वृष्टि करें। वासन्ती का जाति शिरीष वृन्दे बन्धूकवृन्दैरपि चम्पकाद्यै पुष्पैरनेकैरलिभिर्हताग्रैः श्रीमज्जिनेन्द्राङ्घ्रियुगं यजेऽहं श्रीमज्जिनेन्द्राङ्घ्रियुगं यजेऽहम्। ॐ ह्रीं सुमनः सुखप्रदाय पुष्पवृष्टिं करोमि स्वाहा। मंगलारती। दध्युज्ज्वलाक्षत मनोहर पुष्पदीपे पात्रार्पितं प्रतिदिनं महदादरेण त्रैलोक्यमङ्गलसुखालय कामदाह मारार्तिकं तव विभोरवतारयामि। इति मंगलारती अवतरणम्। मंगलारती में दही, अक्षत, पुष्प आदि मंगल द्रव्य दीप के थाल में अवश्य में भी लेना चाहिए। इन मंगल द्रव्यों के द्वारा श्री जिनेंद्र भगवान की आरती करने से समस्त आरत नष्ट होते हैं। अब पूर्ण कलश अर्थात सुगंधित कलश, जो 4 कलशों के मध्य में कलश स्थापित किया था, उसके द्वारा श्री जिनेंद्र देव का अभिषेक। इस पूर्ण कलश के अंतर्गत हमें कंकोल, कपूर, कस्तूरी, अगुरु आदि अनेक सुगंधित द्रव्यों को मिलाना चाहिए और ऐसे सुगंधित जल से श्री जिनेंद्र भगवान का मंगल में अभिषेक करना चाहिए। द्रव्यैरनल्पघनसारचतुः रामोदेवासित समस्तदिगन्तरालैः मिश्रीकृतेन पयसा जिनपुङ्गवानां त्रैलोक्यपावनमहं स्नपनं करोमि। ॐ ह्रीं श्रीं क्लीं ऐं मरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झ्वीं झ्वीं श्वीं श्वीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे। ॐ नमो अर्ते भगवते श्रीमते पूर्णकलशाभिषेकं करोमि स्वाहा, करोमि स्वाहा, करोमि स्वाहा। 24 प्रभु के पूजन को मैं भक्ति भाव से आता हूँ। अब पूर्ण कलश की धारा कर जिनवर को अर्घ्य चढ़ाता हूँ। ॐ ह्रीं सुगंधित जलेन अभिषिंचित जिनाय नमः। जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांति धारा दिव्य पुष्पांजलिं क्षिपेत्। समस्त विश्व की शांति के लिए, समाज में, परिवार में शांति के लिए अब हम करेंगे श्री शांति धारा। अथ शांति मंत्र प्रारभ्यते। शांति प्रभु जी शांति करो, सर्व विघ्न को दूर करो, सर्व विघ्न को दूर करो, घर घर मंगलाचार करो। देव हमारे श्री अरिहंत, गुरु हमारे श्री निर्ग्रंथ। ओम गुरु ओम गुरु ओम गुरुदेव, जय गुरु जय गुरु जय गुरुदेव। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ओम नमो अर्हते भगवते श्रीमते पार्श्वतीर्थंकराय द्वादशगणपरिवेष्टिताय शुक्लध्यानपवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परमसुखाय त्रैलोक्यमहिव्याप्ताय अनन्तसंसारचक्रपरिमर्दनाय अनन्तदर्शनाय अनन्तज्ञानाय अनन्तवीर्याय अनन्तसुखाय सिद्धाय बुद्धाय त्रैलोक्यवशंकराय सत्यज्ञानाय सत्यब्रह्मणे धरणेन्द्रफणामण्डलमण्डिताय ऋष्यारिका श्रावक श्राविका प्रमुख चतुसंघोपसर्गविनाशनाय अघातिकर्मविनाशनाय अघातिकर्मविनाशनाय अस्माकं चतुर्विसंघानां समस्तपरिवाराणां समस्तश्रावक श्राविकाणां अपवायं छिन्दि छिन्दि भिन्दि भिन्दि मृत्युं छिन्दि छिन्दि भिन्दि भिन्दि अतिकामं छिन्दि छिन्दि भिन्दि भिन्दि रतिकामं छिन्दि छिन्दि भिन्दि भिन्दि क्रोधं छिन्दि छिन्दि भिन्दि भिन्दि अग्निं छिन्दि छिन्दि भिन्दि भिन्दि सर्वशत्रुं छिन्दि छिन्दि भिन्दि भिन्दि सर्वोपसर्गं छिन्दि छिन्दि भिन्दि भिन्दि सर्वविघ्नं छिन्दि छिन्दि भिन्दि भिन्दि सर्वभयं छिन्दि छिन्दि भिन्दि भिन्दि स्वरराजभयं छिन्दि छिन्दि भिन्दि भिन्दि सर्वचौरभयं छिन्दि छिन्दि भिन्दि भिन्दि सर्वदुष्टभयं छिन्दि छिन्दि भिन्दि भिन्दि सर्वमृगभयं छिन्दि छिन्दि भिन्दि भिन्दि सर्व आत्मचक्रभयं छिन्दि छिन्दि भिन्दि भिन्दि सर्वपरमन्त्रं छिन्दि छिन्दि भिन्दि भिन्दि सर्वशूलरोगं छिन्दि छिन्दि भिन्दि भिन्दि सर्वक्षयरोगं छिन्दि छिन्दि भिन्दि भिन्दि सर्वकुष्ठरोगं छिन्दि छिन्दि भिन्दि भिन्दि सर्वक्रूररोगं छिन्दि छिन्दि भिन्दि भिन्दि सर्वनरमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वगजमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्व अश्वमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वगोमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वमहिषमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वधनधान्यमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वपत्रमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वपुष्पमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वफलमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वराष्ट्रमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वदेशमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्वविषमारीं छिन्दि छिन्दि भिन्दि भिन्दि सर्ववेतालडाकिनी शाकिनी भयं छिन्दि छिन्दि भिन्दि भिन्दि सर्ववेदनीयं छिन्दि छिन्दि भिन्दि भिन्दि सर्वमोहनीयं छिन्दि छिन्दि भिन्दि भिन्दि सर्वकर्माष्टकं छिन्दि छिन्दि भिन्दि भिन्दि सर्वदुर्भगत्वं छिन्दि छिन्दि भिन्दि भिन्दि। ॐ सुदर्शन महाराज चक्रविक्रम तेजोबल शौर्यवीर्य शान्तिं च कुरु कुरु सर्वजनानन्दनं कुरु कुरु सर्वभव्यानन्दनं कुरु कुरु सर्वगोकुलानन्दनं कुरु कुरु सर्वदेशानन्दनं कुरु कुरु सर्वराजानन्दनं कुरु कुरु सर्वग्रामनगरखेट खरवट मट्टम पत्तन द्रोणमुख संवाहानन्दनं कुरु कुरु सर्वलोकानन्दनं कुरु कुरु सर्वयजमानानन्दनं कुरु कुरु। अस्माकं मम सर्व शारीरिक आदि दुःखं हन हन दह दह पच पच पाचय पाचय कुट कुट शीघ्रं शीघ्रं कुरु कुरु सर्ववशमाने हुं फट् स्वाहा। यत्सुखं त्रिषु लोकेषु व्याधिव्यसनवर्जितम् अभयं क्षेममारोग्यं स्वस्तिरस्तु विधीयते। श्रीशान्तिरस्तु तथास्तु शिवमस्तु तथास्तु कुलगोत्रधनधान्यं सदास्तु तथास्तु। पद्मप्रभ चंद्रप्रभ वासुपूज्य मल्ली वर्धमान पुष्पदंत शीतलमुनिस्रत नेमिनाथ पार्श्वनाथ इत्येभ्यो जिनेभ्यो नमो नमः। इत्यनेन मन्त्रेण नवग्रह शान्त्यर्थं गन्धोदग्धारावर्षणम्। कल्याणमस्तु कमलाभिमुखी सदास्तु दीर्घायुरस्तु कुलगोत्रसमृद्धिरस्तु आरोग्यमस्त्वभिमतार्थफलाप्तिरस्तु भद्रं तवास्तु जिनपुङ्गव भक्तिरस्तु। श्रीमज्जैन जिनार्चित प्रकटित स्याद्वाद रत्नाकर सद्धर्मामृत चंद्र सुश्रुत करो लावण्य रत्नाकर मोक्षद्वार कपाट पाटन पटु प्रध्यान रत्नाकर भौमो भूरि गुणाकरो विजयते योगीन्द्र रत्नाकर योगीन्द्र रत्नाकर। सम्पूजकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः। ॐ शान्तिः मंगलम भूयात्। श्री जिनेन्द्र देव के चरणों में अर्घ्य अर्पण करें। उदक चंदन तंडुल पुष्प कैश चरु सुदीप सुधूप फलार्घ्य कै धवल मंगल गान रवाकुले जिन गृहे जिन नाथ महम यजे। तुम मोक्ष महाप्रद सुखकारी हो शांतिनाथ शांतिकारी। आठों द्रव्यों को साथ चढ़ा बन जाए हम भी अविकारी। तीर्थंकर चक्री कामदेव हो तीन पदों के तुम धारी। प्रभुवर की पूजा करने से मिट जाती भव की बीमारी। ओम ह्रीं अष्टादश दोष रहिताय देवाधिदेव श्री कल्पतरु शांतिनाथ जिनेन्द्राय जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपेत्। आह्वान स्थापना। ॐ ह्रीं वृषभादिवीरान्त चतुर्विंशति तीर्थंकर समूह अत्र अवतर अवतर संभो षट् आह्वानम्। अत्र तिष्ठ तिष्ठ ठ ठ स्थापनम्। अत्र मम सन्निहितो भव भव षट् सन्निधिकरणम्। 2400 भगवान के चरणों में अर्घ्य चढ़ाएंगे। जल फल आदि अर्घ बनाई भाव से, अनर्घ पद हित भक्ति रचाई चाव से। जिन शासन का चक्र प्रवर्तन करे रहे, 2400 जिनवर भव संकट हरे रहे। ॐ ह्रीं वृषभादि वीरांत चतुर्विंशति तीर्थंकरेभ्यो जलादि अर्घ्यं निर्वपामीति स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपे। माँ जिनवाणी की आवान स्थापना। ॐ ह्रीं जिनमुखोद्भव सरस्वती देवी अत्र अवतर अवतर संभव षट् आह्वानम्। अत्र तिष्ठ तिष्ठ ठ ठ इति स्थापनम्। अत्र मम सन्निहितो भव भव वषट् इति सन्निधिकरणम्। अर्घ्य नीर गंध वस्त्र आदि अर्घ भाव से लिया, आपका विधान मात भक्ति भाव से किया। दिव्य देशना महान है जिनेश आपकी, माते अर्चना हरे प्रवंचना विभाव की, माते अर्चना हरे प्रवंचना विभाव की। ॐ ह्रीं जिन्मुखोद्भव सरस्वती वाग्वादिनी प्रथमानुयोग करणानुयोग चरणानुयोग द्रव्यानुयोग जिनवाणी महादेव्ये जलादि अर्घ्यं निर्वपामीति स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपे। गणधर परमेष्टि की आवान स्थापना। ॐ ह्रीं चतुष्षष्टि रिद्धि संपन्न सर्वगणधर महामुनीन्द्राः अत्र अवतर अवतर संभो षट् इति आह्वानम्। अत्र तिष्ठ तिष्ठ ठ ठ इति स्थापनम्। अत्र मम सन्निहितो भव भव वषट् इति सन्निधिकरणम्। अर्घ कर्म अष्ट से लड़ने हेतु भेष दिगंबर धार लिया, शायिक पद की अभिलाषा से कर्म अरि पर वार किया। जल फल आदि 8 द्रव्य से करता प्रभु का अभिनंदन, मुनिगण की स्वामी है गणधर, उनका मैं करता अर्चन, उनका मैं करता अर्चन। ॐ ह्रीं चतुष्षष्टि रीति संपन्न सर्वगणधर महामुनीन्द्रेभ्यो जलादि अर्घ्यं निर्वपामीति स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपेत्। समस्त पूर्वाचार्य परंपराचार्य गुरुदेव की आह्वान स्थापना। ॐ ह्रूं समस्त पूर्वाचार्य परंपराचार्य उपाध्याय मुनिराज अत्र अवतर अवतर संभो षट् आह्वानम्। अत्र तिष्ठ तिष्ठ ठ ठ स्थापनम्। अत्र मम सन्निहितो भव भव षट् सन्निधिकरणम्। जल चंदन अक्षत दीप धूप नैवेद्य हरित फल लाया हूँ, अंतर में भक्ति भाव लिए ऋषिराज शरण में आया हूँ। नवकोटि न्यून त्रय मुनियों को मैं वंदन बारंबार करूँ, बन जाऊँ मुनि मन सम निर्मल यह शुद्ध भावना हृदय धरूँ। ॐ ह्रीं श्री अढ़ाई द्वीपस्थ न्यूनत्रय नवकोटि मुनिराज चरणेभ्यो पंचम श्रुत केवली आचार्य श्री भद्रबाहु स्वामी, आचार्य कुंद कुंद स्वामी, भट्टा कलंक स्वामी, समंत भद्र स्वामी, जिनसेन स्वामी आदि समस्त पूर्वाचार्य परंपराचार्य चरणेभ्यो अक्कीवाट विद्यासागर गुरुदेव, चारित्र चक्रवर्ती आचार्य शांति सागर जी गुरुदेव, आचार्य श्री महावीर कीर्ति जी गुरुदेव, आचार्य विमल सागर जी, आचार्य वीर सागर जी, आचार्य शिव सागर जी, आचार्य धर्म सागर जी, आचार्य अजित सागर जी, तपस्वी सम्राट आचार्य सन्मति सागर जी आदि समस्त आचार्य उपाध्याय मुनिराज चरणेभ्यो जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपेत्। ये अष्ट द्रव्य का थाल सजा नित्य पूजन करने आता हूँ, मैं देख तुम्हारी मूर्ति को तब पद को ही ललचाता हूँ। गुरुवर की पूजा करने से मन की आकुलता मिटती है, भव भव के बंध कटे सारे, मुक्ति रानी उन्हें वरती है। ओम ह्रूं परम पूज्य भारत गौरव गणाधिपति गणधराचार्य श्री कुंथ सागर जी गुरुदेव, आचार्य श्री वर्धमान सागर जी गुरुदेव, वैज्ञानिक धर्माचार्य श्री कनकनंदी जी गुरुदेव, आचार्य श्री पद्मनंदी जी गुरुदेव, आचार्य श्री देवनंदी जी गुरुदेव, आचार्य श्री सुविधि सागर जी गुरुदेव, आचार्य श्री कुशाग्र नंदी जी गुरुदेव, आचार्य श्री गुणधर नंदी जी गुरुदेव, आचार्य श्री गुणनंदी जी गुरुदेव, आचार्य श्री गुप्ती जी गुरुदेव, आचार्य श्री वैराग्य नंदी जी गुरुदेव आदि समस्त आचार्य उपाध्याय मुनिराज चरणेभ्यो जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपेत। समक्ष विराजमान गुरुओं के चरणों में भी अर्घ्य चढ़ाएं। जल चंदन आदि लाऊं और सुंदर अर्घ बनाऊं, मैं पद अनर्घ को पाऊं, गुरु चरणन अर्घ चढ़ाऊं। ओम रूम परम पूज्य गुरुदेव चरणेभ्यो जलादि अर्घ्यं निर्वपामिति स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपेत। देवी पद्मावती का अर्घ। ओम ह्रीं पद्मावती देवी अत्र अवतर अवतर संवोषट आह्वानम्, अत्र तिष्ठ तिष्ठ ठय ठय स्थापनम्, अत्र मम सन्निहितो भव भव षट् सन्निधिकरणम्। पार्श्व प्रभु को निज मस्तक पर धारी पद्मावती माता, पार्श्व भक्त की तुम सहयोगी कष्ट मिटाती जगत्राता। जिन पूजा में यज्ञ भाग दे तुम्हें बुलाए आ जाओ, पार्श्व प्रभु की यशो पताका फिर जग में फहरा जाओ। ओम ह्रीं श्रीं क्लीं ऐं अरं श्रीं पद्मावती महादेवी तुभ्यम इदम अर्घ्यम पाद्यम गंधम दीपम धूपम चरुं बलिं स्वस्तिकम अक्षतं यज्ञभागं च यजामहे यजामहे प्रतिगृह्यतां प्रतिगृह्यतां स्वाहा। एक अर्घ्य और। ओम आं क्रों ह्रीं इंद्रादि दश दिक्पाल देव चतुर्लोकपाल देव पंचकुमार देव अत्रस्थ विजयभद्र वीरभद्र माणिभद्र भैरवापराजित पंचक्षेत्रपाल जिनालय संबंधी नगर संबंधी संघ संबंधी ग्रह संबंधी समस्त रक्षक यक्ष क्षेत्रपालः चतुर्विंशति तीर्थंकर संबंधी समस्त यक्ष यक्षी षण्णवति क्षेत्रपालाः तुभ्यम इदम अर्घ्यम पाद्यम गंधम दीपम धूपम चरुं बलिं स्वस्तिकम अक्षतं यज्ञभागं च यजामहे यजामहे प्रतिगृह्यतां प्रतिगृह्यतां स्वाहा। शांति शांतिधारा दिव्य पुष्पांजलिं क्षिपेत। हाथों में पुष्प अथवा पीले चावल आदि लेकर के शांति पाठ विसर्जन आदि करें। शांतिनाथ हे जगहितकारी शांति प्रदाता मंगलकारी सौम्य शांत प्रतिमा जो लखता भवसागर से वह नर तिरता शरण तुम्हारी जो भी आता मंगलमय शिव पद पा जाता पूजा प्रतिदिन भाव से करता वह नर कभी न दुख में पड़ता। शांति धारा करें। शांति धारा तुम्हें चढ़ाऊं प्रभु सम शांति में पा जाऊं जग जीवों को शांति कर दो धर्म सुधारस सब में भर दो दुखी दरिद्री रहे ना कोई सबकी मति धर्ममय होई देव गुरु की शरणा पाए भव दुखों से ना घबराए राजा प्रजा सभी नर नारी भक्ति करती सभी तुम्हारी भक्त सिवे भगवान है बनते मुक्ति रमा पा सुख में रमते। हाथ जोड़े विसर्जन पाठ। प्रमादवश मैंने प्रभो की पूजा में चूक अज्ञानी हूँ नाथ मैं क्षमा करो शिव भूप भक्ति भाव में मन लगा पाऊँ तुम समरूप चरण शरण पाप की काटूं कर्म अनूप तीन काल त्रैलोक्य में कोई न सच्चा देव जगत भ्रमण अब तक किया पूजे देव कुदेव सत्य लगन हुई आपसे मिट गई मन की प्यास सम्यक दर्शन निधि मिले छूटे भव के त्रास श्री जिन पूजन यज्ञ में आए जो जो देव धर्म प्रेम रख जिन भुवन आए नित्य सदैव। ओम आं क्रों ह्रीं अस्मिन् नित्य पूजाभिषेक समये आगच्छत सर्वे देवाः स्वस्थाने गच्छतः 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 जह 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 स्वाहा इत्याशीर्वादः पुष्पांजलिं क्षिपेत्। 9 बार नमोकार। जो स्थापना की थी उसकी आशिका ले गंधोदक आदि की भी वंदना करें। श्री जिनवर की आशिका लीजे शीश चढ़ाए, भव भव के पातक कटे दुख दूर हो जाए। गंधोदक लेते हुए गंधोदक की वंदना भी करते जाए। मुक्ति श्री वनिता करोदकमिदं पुण्याङ्कुरोत्पादकं नागेन्द्र त्रिदशेन्द्र चक्र पदवी राज्याभिषेकोदकं स्यात् सज्ञान चरित्र दर्शनलता संसिद्धि सम्पादकं कीर्ति श्री जय साधकं तव जिन स्नानस्य गन्धोदकं नेत्रद्वन्द्वरुजो विनाशनकरं गात्रं पवित्रीकरं वातोपित्तकफादिदोषरहितं गात्रं च सत्रं भवेत्। कामालाक्षय कुष्ठरोग विषमग्राहक्षयङ्कारि तत् श्रीमत्पार्श्वजिनेन्द्र पादयुगल स्नानस्य गन्धोदकं घातिव्रात विघात जात विपुल श्रीकेवलज्योतिषो देवस्यास्य पवित्रगात्रकलनात् पूतं हितं मङ्गलं कुर्याद्भव्यभवार्तिदावशमनं स्वरमोक्षलक्ष्मीफलं प्रोद्यद्धर्मलताभिवर्धनमिदं सद्गन्धगन्धोदकं निःशेषाभ्युदयोपभोग फलवत् पुण्याङ्कुरोत्पादकं धृत्वा पङ्कनिवारकं भगवतः स्नानोदकं मस्तके ध्यातो विश्वमुनीश्वरैरभिनुतौ प्रेक्षावतामर्चितौ इन्द्राद्यैर्मुहुरर्चितौ जिनपतेः पादौ समभ्यर्चये, पादौ समभ्यर्चये। इस प्रकार गंधोदक की वंदना भी करना चाहिए। गंधोदक को अपने शरीर पर भी लगाना चाहिए और गंधोदक को अपने घर आदि में भी छिड़कना चाहिए। इस प्रकार से यह अभिषेक विधि पूर्ण हुई। अब 3 बार उठ बैठ करके श्री जिनेंद्र देव के चरणों में बारंबार नमन करें। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ, तुभ्यं नमः क्षितितलामलभूषणाय, तुभ्यं नमस्त्रिजगतः परमेश्वराय, तुभ्यं नमो जिनभवोदधिशोषणाय। देवादिदेव शांतिनाथ भगवान की जय। गणधराचार्य श्री कुंतसागर जी गुरुदेव की जय। वैज्ञानिक धर्माचार्य श्री कनकनंदी जी गुरुदेव की जय। परम पूज्य प्रज्ञा योगी आचार्य श्री गुप्ती नंदी जी गुरुदेव की जय। श्रीमद् जैन धर्म की जय।